ॐ श्रीपरमात्मने नमः अथ सप्तमोऽध्यायः श्रीभगवानुवाच मय्यासक्तमनाः जन्मदाश्रयः असंशयं समग्रं माय यथा ज्ञास्यसि तच्छृणु ज्ञानन्तेऽहंसविज्ञानमिदं वक्ष्याम्यशेषतः भूयोऽन्यज्ञातव्यमवशिष्यते मनुष्याणां सहस्रेषु कश्चिद्यतति सिद्धये यततामपि सिद्धानां कश्चिन्मां वेत्ति तत्त्वतः भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहङ्कारयतीयं मे भिन्ना प्रकृतिरष्टधा अपरेयमितस्त्वन्यां प्रकृतिं विद्धि मे जीवभूताम् जीवभूतां महाबाहो ययेदन्धार्यते जगत् एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहङ्कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरन् नान्यत्किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेयप्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः हे पौरुषन्दृषु पुण्यो गन्धः च तेजश्चास्मि विभावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थसनातनं बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहङ्कामरागविवर्जितं धर्माविरुद्धो भूतेषु कामोऽस्मि भरतर्षभ ये चैव सात्विकाभावा राजसास्तामसाश्च ये मत्त एवेति तान्विद्धि न त्वहन्तेषु ते मयि त्रिभिर्गुणमयैर्भावैरेभिः जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययं दैवीह्येषा मम माया दुरत्यया मामेवये ये प्रपद्यन्ते मायामेतान्तरन्ति ते न मान्दुष्कृतिनो मूढाः प्रपद्यन्ते न राधमाः माययापहृतज्ञाना आसुरं भावमाश्रिताः चतुर्विधा भजन्ते माय जनास्सुकृतिनोऽर्जुन आर्तो जिज्ञासुरर्थार्थी ज्ञानी च भरतर्षभ तेषा ज्ञानी नित्ययुक्त एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनोत्यर्थमहं स च मम प्रियः उदाराः सर्वे वैते ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा बहूनाय जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति समःत्मासु सुदुर्लभः कामैस्तैस्तैर्हृदज्ञानाः प्रपद्यन्तेऽन्यदेवताः तन्त नियममास्थाय प्रकृत्या नियतास्वया यो यो यां यान्तनुं भक्तश्रद्धयार्चितुमिच्छति तस्य तस्याचलां श्रद्धां तामेव विदधाम्यहं सतया श्रद्धया युक्तस्तस्याराधनमीहते लभते च ततः कामान्मयैव विहितान् हितान् अन्तवत्तु फलं तद्भवत्यल्पमेधसाम् देवान्देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः परं भावमजानन्तो नाहं प्रकाशः सर्वस्य योगमायासमावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मान्तु वेद न कश्चन इच्छा द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्वे यान्ति परन्तप येषान्त्वन्तगतं पापाय जनानां पुण्यकर्मणाम् मोह मामा ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रताः जरामरणमोक्षाय मामाश्रित्ययतन्ति ये ते ब्रह्म तद्विदुः कृत्स्नमध्यात्मं कर्म चाखिलं साधिभूताधिदैवं मां साधियज्ञै च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानविज्ञानयोगो नाम सप्तमोऽध्यायः